सूर्यशतकम् जम्भारातीभकुम्भोद्भवमिव दधतः सान्द्रसिन्दूररेणुम् रक्तासिक्ता इव उभैरुदयगिरितटी धातुधाराद्रवस्य आयान्त्यातुल्यकालम् कमलवनरुचे वारुणो वो विभूत्यै भूयासुर्भासयन्तो भुवनमभिनवा भानवो भानवीयाः भक्तिप्रह्वाय दातुम् मुकुलपुटकुटीकोटरक्रोडलीनाम् लक्ष्मीमाक्रष्टुकामा इव कमलवनोद्घाटनम् कुर्वते ये कालाकारान्धकारानपतितजगत्साध्वसध्वंसकल्याः कल्याणम् वः क्रियासु किसलयरुचयस्ते करा भास्करस्य गर्भेष्वम्भोरुहाणाम् शिखरिषु च शिताग्रेषु तुल्यम् पतन्तः प्रारम्भे वासरस्य व्युपरतिसमये चैकरूपास्तथैव निष्पर्यायम् प्रवृत्तास्त्रिभुवनभवनप्राङ्गणे पान्तु युष्मान् ऊष्माणम् सन्तताध्वश्रमजमिव भृशम् बिभ्रतो ब्रध्नपादाः प्रभ्रश्यत्युत्तरीयत्विषितमसि समुद्वीक्ष्य वीतावृतीम् प्राग् जन्तूंस्तन्तून्यथायानतनुवितनुते तिग्मरोचिर्मरीचीन् ते सान्द्रीभूय सद्यः क्रमविशददशाशादशाली विशालम् शश्वत्सम्पादयन्तोऽम्बरममलमलम् मङ्गलम् वो दिशन्तु न्यक्कुर्वन्नोषधीशे मुषितरुचिशुचे वौषधीः प्रोषिताभा बास्वद्ग्रावोद्गतेन प्रथममिव कृताभ्युद्गतिः पावकेन पक्षच्चेदव्रणासृक्सृत इव दृषदो दर्शयन् प्रातरद्रेः आताम्रस्तीव्रभानोरनभिमतनुदेस्तात् गभस्त्युद्गमो वः शीर्णघ्राणाङ्घ्रिपाणीन् व्रणिभिरपघनैर्घर्गराव्यक्तघोषान् दीर्घाघ्रातानघौघैः पुनरपि घटयत्येक उल्लाघयन् यः घर्मांशोस्तस्य वोऽन्तर्द्विगुणघनघृणा निघ्ननिर्विघ्नवृत्तेः दत्तार्घाः सिद्धसङ्घैर्विदधतु घृणयः शीघ्रमंहो विघातम् बिभ्राणावामनत्वम् प्रथममथ तथैवांशवः प्रांशवो वः क्रान्ताकाशान्तरालास्तदनु दश दिशः पूरयन्तस्ततोऽपि ध्वान्तादाच्छिद्य देवद्विष इव बलितो विश्वमाश्वश्नुवानाः कृच्छाण्युच्छ्राय हेलोपहसितहरयो हारिदश्वाहरन्तु उद्गाढेनारुणिम्ना विदधति बहुलम् येरुणस्यारुणत्वम् मूर्धोद्धूतौ खलीनक्षतरुधिररुचो ये रथाश्वाननेषु शैलानाम् शेखरत्वम् श्रितशिखरशिखास्तन्वते ये दिशन्तु प्रेङ्खन्तः खेखरांशोः खचितदिनमुखास्ते मयूखाः सुखम् वः दत्तानन्दाः प्रजानाम् समुचितसमयाकृष्टसृष्टैः पयोभिः पूर्वाह्णे विप्रकीर्णा दिशि दिशि विरमत्यह्नि संहारभाजः दीप्तांशोर्दीर्घदुःखप्रभवभवभयोदन्वदुत्तारणावो गावो वः पावनानाम् परमपरिमिताम् प्रीतिमुत्पादयन्तु बन्धध्वंसैकहेतुम् शिरसि नतिरसाबद्धसन्ध्याञ्जलीनाम् लोकानाम् ये प्रबोधम् विदधति विपुलाम् भोजखण्डाशयेव युष्माकम् ते स्वचित्तप्रथितपृथुतरप्रार्थनाकल्पवृक्षाः कल्पन्ताम् निर्विकल्पम् दिनकरकिरणाः केतवः कल्मषस्य।